नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः अष्टमः नवमश्च श्लोकौ अहमत्र पठामि। नैव किञ्चित् करोमीति तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। अथ श्लोकस्य पदच्छेदः। न एव किञ्चित् करोमि इति युक्तः मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रबलन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते इति धारयन्। अनन्तरं श्लोकस्य अन्वयः। तत्त्वविद् युक्तः अहं किञ्चित् न करोमि इति मन्येत सः पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि इन्द्रियार्थेषु इन्द्रियाणि धारयन् इति वर्तन्ते। अन्ते श्लोकस्य सारांशश्च। तत्त्वज्ञानी कर्मयोगी कार्याणि पश्यति शृणोति स्पृशति जिघ्रति भक्षयति चलति निद्राति श्वसिति वदति विसृजति गृह्णाति नेत्रे उद्घाटिते निमीलिते प्रभृतीनि कर्माणि कुर्वन्नपि अहं न करोमि देहेन्द्रियाणि तेषां व्यापारं कुर्वन्तीति मन्ये। धन्यवादः।